संस्कृतमस्ति कलायाः भाषा। भरतमुनिना विरचितं नाट्यशास्त्रं संस्कृतेन अस्ति। एषा तादृशी भाषा यस्याः सम्बन्धः प्रायः सर्वविषयैः सह अस्ति। अतः नृत्यसंस्कृतयोः अपि परस्परं सम्बन्धः अस्ति इति दृढतया वक्तुं शक्नुमः। एतस्मिन् वर्षे विश्वनृत्यदिवसम् अभिलक्ष्य संस्कृतभारत्याः USA कनाडा प्रभागाभ्यां लोकाः सुभाषितेषु नृत्यचलच्चित्राणि कर्तुं पृष्टाः आसन्। ततः प्राप्तेषु कानिचन चितानि नृत्ययुतानि लघुचलच्चित्राणि अत्र प्रथमवारं प्रदर्श्यन्ते। नर का आभूषण रूप है, रूप का आभूषण गुण है, गुण का आभूषण ज्ञान है और ज्ञान का आभूषण क्षमा है। संपत् सरस्वती सत्यं संतानं सतनुग्रहः सप्ताः सुकृतसंभारः सकाराः सप्त दुर्लभाः। नमस्ते आंटी, दुर्लभाः के कति सन्ति अस्मिन् लोके? अस्मिन् लोके सप्त दुर्लभाः सन्ति। सम्पत्तिः, सरस्वती अर्थात् विद्या, सत्यं, सन्ततिः, सज्जनानां कृपा, सत्ता प्राप्तिः, सुकृत संग्रहः च। धन्यवादः। विजेतव्या लङ्का चरणतरणीयः जलनिधिः शरणतरणीयः चरनिधिः विपक्षः पौलस्य विपक्षः पौलस्यः रणभुवि सहायाश्च कपयः रणभुवि सहायाश्च कपयः तथापि एकः रामः सकलम् अवदीत् राक्षसकुलं सकलम् अवदीत् राक्षसकुलम् अवदीत् राक्षसकुलम् क्रिया सिद्धिः सत्वे भवति महता
न उपकरणे धनुः पौष्पं मौर्वी मधुकरमयी धनुः पौष्पं मौर्वी मधुकरमयी चञ्चलदृशां द्रशां कोणो बाणः सुहृदपि जडात्मा हिमकरः स्वयं च एकः अनङ्गः स्वयं च एकः अनङ्गः सकलभुवनं व्याकुलयति सकलभुवनं व्याकुलयति क्रियासिद्धिः सत्त्वे भवति महतां न उपकरणे अयं निजः परो वेत्ति अयं निजः परो वेत्ति गणनां लघुचेतसाम् उदार चरितानां तु वसुधैव कुटुम्बकम् वसुधैव कुटुम्बकम् आकाशात् पतितं तोयम् यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रतिगच्छति सरलभाषा संस्कृतं सरसभाषा संस्कृतं सरस सरलमनोज्ञमङ्गलदेव भाषा संस्कृतं मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतं मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम् देवभाषा संस्कृतं वेदभाषा संस्कृतं भेदभावविनाशकं खलु दिव्यभाषा संस्कृतम् अमृतभाषा संस्कृतम् अतुलभाषा संस्कृतम् सुकृतिगणहृति परिलसित शुभवरद भाषा संस्कृतम् भुवनभाषा संस्कृतं भवनभाषा संस्कृतं भरतभुवि परिलसित काव्यमनोज्ञ भाषा संस्कृतम् शस्त्रभाषा संस्कृतं शास्त्रभाषा संस्कृतं शस्त्रशास्त्रमृगर्ष भारत राष्ट्रभाषा संस्कृतम् एवमेव भवन्तः अपि सुभाषितेषु
श्लोकेषु स्तोत्रेषु वा नृत्यप्रस्तुतिं कृत्वा स्वीयेषु जनसञ्चारमाध्यमेषु स्थापयित्वा संस्कृतप्रचारे सहयोगिनः भवन्तु। जयतु संस्कृतं, जयतु भारतम्।